महादेवः भष्टे लोके विपरार्थावसाने
यत्ते यत्तं कालवेगेन याते भवानेन शिष्यते चेतशून्यः योऽयं कालस्तस्थिते व्यक्तबन्धो तेऽप्यामावश्चैतते येन विश्वम् इमे जातिर्वत्सरान्तो महीयान् तं तेषान्तेन फलां प्रपद्ये मर्त्यो मृत्युर्व्याधभीतः पलायन् लोकान् सर्वान् निर्भयन्नाद्यगच्छत् तत्पादाब्जं प्राप्य यदुच्छयाद्य स्वस्थश्येते मृत्युरस्मादभीति सत्यं घोरादुग्रसेनात्मजानः त्याहित्रस्तान् मृत्युमित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशात्मशिष्टाः जन्मने मय्योपपापो मां मुञ्चात्मसुगला समुद्विजे भवद्भेदोः सदाहं वीरधीः भवसंहर विश्वात्मन्नलो रूपमलोकितम् शङ्खचक्रगदापद्मश्रयादित्यं चतुर्भुजम् विश्वं निवेदत्स्वतमो विहान्ते यथावकारं पुरुषः परो भवान् विभक्ति सोऽयं मागर्भवो भूत् अहो नृलोकस्य विडम्बनं हिनत श्रीभगवानुवाच तमेव बोधसत्ये भूस्पृश्निस्वायं भुवेशति तदायं सुतपानाम प्रजापतिरकल्मषः युगान्ते ब्रह्मणा विष्णो प्रजासर्गे यदातः सन्नियम्येन्द्रियग्रामं देवादे परमं तपः वर्षपातातमनिमर्मकालनुदाननो सहमानो सुरलो विधूतमनो मलो क्षीर्णवर्णानिलाहारो उपशान्तेन चेतसा मद्भक्तामानभीप्सन्तो मदाराधमीहतुः एवं वा तप्यतोऽस्ति ब्रह्मतपः परमदुष्करम् दिव्यवर्षसहस्राधिकादशेयुर्मदात्मनोः कलावां परितुष्टोऽहममूढवपुषानघे तपसा श्रद्धया नित्यं भक्त्या प्रतिभावितः राजराजं वरदराद्युवयो कामदिच्छया प्रियतां नर इत्युक्ते मातृशो मामृतस्तुतः अदृतग्राम्यविषयो अनभक्तो ददम्पति नवव्राते पवर्गं मे मोहितो मम मायया तदे मयि मां लब्धावरं मत्सदृशं सुतं ग्राम्यान् भोगानुकुञ्जातां मां प्राप्तमनोरथो अयस्वान्यतमं लोके श्रीलोकारिगुणैः समम् आं सुतो वामफलं वृष्टिगर्भैश्रुतः तयोर्वाङ्मुनरेवाहन्मदित्यामासकश्यपात् उपेन्द्र इति विख्यातो वामनत्वाच्च वामनः तृतीयेऽस्मिन् भवे अन्वैतेनैव पुरुषार्थवाम् जातो भूयस्तयोरेव सत्यं मे भारतं जते एतद्वादर्शितं लोकं प्राप्य किमस्मरणाय मे नान्यथा भद्रवज्ञानं मध्यलिङ्गेन जायते युवां मां पुत्रभावेन ब्रह्मभावेन चासकृत चिन्तयन्तो कृतस्नेहौ यास्येथे मद्गतिं पराम् श्रीशुकोवाच इत्युक्त्वासीभ्यस्तूष्णे भगवानात्ममायया विद्यो सम्पश्यतो सद्यो गोपप्राकृतः शिशुः ततश्च चोरितफलप्रचोदितः स्वतं तमादाय सुसूतिकाग्रहात् यदा बहिर्गन्तुमियेत तर्हि च ध्यायोतमायाजनिसन्तजायया तया हृतप्रत्यय सर्वभृत्रिशो द्वास्तेन पौरुष्वविनायितेष्वथा प्रायस्तु सर्वा विहिता दुरत्यया बृहत्तमानाय सतीकलिम्भरैः तां कृष्णवाहे वसुदेव आगते स्वयं च पर्यन्तरिधारमो रवेः प्रवर्षपर्जन्य उपांशगर्भितः श्वेतोऽम्लकाकारि निवारयन् धनैः गम्भीरतो योगलवो निवेदिना भयानकावलचक्राकुलानभि मार्गं ततो सिन्धुरिव श्रियपतेः नन्दव्रजं शौरिरुपेत तत्र तान् गोपान् प्रसुप्तानुपलभ्य निद्रया सुतं यशोदाशयने निधाय तत्सतां पदाय पुनर्ग्रहानकात् देवत्याशयनेन्यस्य वसुदेवोचदारिका प्रतिमुच्च पदोर्लोहमास्ते पूर्वपदावृतः यशोदानन्दपत्नी जजातं परमबुद्ध्यता नदलिङ्गं परिश्राम